नमो दन्धभ्याय नमो नमो दन्धभ्याय च दुन्धभ्याय नमो नमो दन्धभ्याय च दुन्दुभ्याय च दुन्दुभ्याय च हनन्याय च दुन्दुभ्याय च हनन्याय चाहनन्याय हनन्याय च चाहनन्याय च चाहनन्याय च चाहनन्याय च हनन्याय च चाहनन्याय हनन्याय च नमो नमश्चाहनन्याय हनन्याय च नमः आहनन्यायेत्या हनन्याय च नमो नमश्च च नमो धृष्णवे नमश्च च नमो धृष्णवे नमो धृष्णवे नमो नमो धृष्णवे च धृष्णवे नमो नमो धृष्णवे च धृष्णवे च धृष्णवे च प्रभुषाय च धृष्णवे च प्रभुषाय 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 च नमो नमश्च प्रभुषाय च नमः प्रभुषायेति प्रभुषाय च नमो नमश्च च नमो धूताय नमश्च च नमो धूताय नमो धूताय नमो नमो धूताय च धूताय नमो नमो धूताय च धूताय च प्रहिताय च धूताय च प्रहिताय च प्रहिताय च प्रहिताय च प्रहिताय च प्रहिताय च प्रहिताय च नमो नमश्च प्रहिताय च नमः प्रहितायेति प्रहिताय च नमो नमश्च च नमो निषङ्गिणे नमश्च च नमो निषङ्गिणे नमो निषङ्गिणे नमो नमो निषङ्गिणे च निषङ्गिणे नमो नमो निषङ्गिणे च निषङ्गिणे च निषङ्गिणे च श्रीमते च निषङ्गिणे च श्रीमते निषङ्गिण इति निषङ्गिणे चेषुधिमत इषुधिमते च चेषुधिमते च इषुधिमते च नमो नमः चेषुधिमत इषुधिमते च नमः इषुधिमत इति इषुधिमते च नमो नमः च नमः तीक्ष्णेषवे नमः च नमः तीक्ष्णेषवे नमस्तेक्ष्णेषवे नमो नमस्तेक्ष्णेषवे च तीक्ष्णेषवे नमो नमस्तेक्ष्णेषवे च तीक्ष्णेषवे आयुधने च तीक्ष्णेषवे चायुधने तीक्ष्णेषव इति तीक्ष्ण ईशवे चायुधन आयुधने च चायुधने च चायुधने च चायुधने च आयुधने च चायुधिन आयुधने च नमो नमश्चायुधिन आयुधने च नमः नमो नमः च नमः स्वायुधाय नमः च नमः सायुधाय नमः स्वायुधाय नमो नमः स्वायुधाय नमो नमः स्वायुधाय च स्वायुधाय च सुधन्वने च स्वायुधाय च सुधन्वने स्वायुधायेति सु आयुधाय च सुधन्वने च सुधन्वने च सुधन्वने च सुधन्वने च सुधन्वने च च नमो नमश्च सुधन्वने च नमः सुधन्वन इति सुधन्वने च नमो नमश्च च नमः श्रुत्याय नमश्च च नमः श्रुत्याय नमः श्रुत्याय नमो नमः श्रुत्याय च श्रुत्याय नमो नमः श्रुत्याय च श्रुत्याय च पथ्याय च
नृत्याय श्रुत्याय च पथ्याय चमत्याय वत्याय च चमत्याय च चमत्याय च चमत्याय च पथ्याय च पथ्याय पथ्याय च नमो नमश्च पथ्याय पथ्याय च नमः च नमो नमश्च च नमः काट्याय काट्याय नमश्च च नमः काट्याय नमः काठ्याय काठ्याय नमो नमः काठ्याय च काठ्याय नमो नमः काठ्याय च काट्याय च काट्याय काट्याय च नीप्याय नीप्याय च काट्याय काट्याय च नीप्याय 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 च नीप्याय च नीप्याय च नीप्याय च नीप्याय च नीप्याय नीप्याय च नमो नमः च नीप्याय नीप्याय च नमः नमो नमश्च च नमः सूर्याय सूर्याय नमश्च च नमः सूर्याय नमः सोऽध्याय सोऽध्याय नमो नमः सोऽध्याय च सोऽध्याय नमो नमः सोऽध्याय च सूर्याय च सूर्याय सूर्याय च सरस्याय सरस्याय च सूर्याय सूर्याय च सरस्याय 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 च सरस्याय च सरस्याय च सरस्याय च सरस्याय च सरस्याय सरस्याय च नमो नमश्च सरस्याय सरस्याय च नमः च नमो नमः च नमो नाध्याय नाध्याय नमः च नमो नाध्याय नमो नाध्याय नाध्याय नमो नमो नाध्याय च नाध्याय नमो नमो नाध्याय च नाध्याय च नाध्याय नाध्याय च वैशन्ताय वैशन्ताय च नाध्याय नाध्याय च वैशन्ताय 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 च वैशन्ताय च वैशन्ताय च वैशन्ताय च वैशन्ताय च वैशन्ताय वैशन्ताय च नमो नमः च वैशन्ताय वैशन्ताय च नमः च नमो नमश्च च नमः कोप्याय कोप्याय नमश्च च नमः कोप्याय नमः कोप्याय गोप्याय नमो नमः कोप्याय च गोप्याय नमो नमः कोप्याय च कोप्याय च कोप्याय कोप्याय च भट्याय भट्याय च कोप्याय कोप्याय च भट्याय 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 च भट्याय च भट्याय च भट्याय च भट्याय च भट्याय भट्याय च नमो नमश्च भट्याय भट्याय च नमः च नमो नमः च नमो वर्ष्याय वर्ष्याय नमः च नमो वर्ष्याय नमो वर्षाय वर्षाय नमो नमो वर्षाय च वर्षाय नमो नमो वर्षाय च वर्ष्याय च वर्ष्याय वर्ष्याय च वर्ष्याय वर्ष्याय च वर्ष्याय वर्ष्याय च वर्ष्याय वर्षाय वर्षाय च वर्षाय च वर्षाय च वर्षाय च अवर्ष्याय च वर्ष्याय वर्ष्याय च नमो नमः च वर्ष्याय वर्ष्याय च नमः नमो नमश्च च नमो मेघ्याय मेघ्याय नमश्च च नमो मेघ्याय नमो मेघ्याय मेघ्याय नमो नमो मेघ्याय च मेघ्याय नमो नमो मेघ्याय च मेघ्याय च मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च मेघ्याय मेघ्याय च विद्युत्याय च विद्युत्याय विद्युत्याय च विद्युत्याय च विद्युत्याय च विद्युत्याय च विद्युत्याय च विद्युत्याय विद्युत्याय च नमो नमश्च विद्युत्याय विद्युत्याय च नमः विद्युत्यायेति विद्युत्याय च नमो नमश्च नमः ईद्रियाय ईद्रियाय नमश्च नमः ईद्रियाय नम ईद्रियाय ईद्रियाय नमो नम ईद्रियाय चेद्रियाय नमो नम ईद्रियाय च ईद्रियाय चेद्रियाय ईद्रियाय च तप्याय तप्याय चेद्रियाय चेद्रियाय च तप्याय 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 च तप्याय च तप्याय च तप्याय च तप्याय च तप्याय तप्याय च नमो नमश्च तप्याय तप्याय च नमः तप्याय च नमो नमश्च नमो वाच्याय वाच्याय नमश्च नमो वाच्याय नमो वात्याय वात्याय नमो नमो वात्याय च वात्याय नमो नमो वात्याय च वाच्याय च वाच्याय वाच्याय च रेश्म्याय रेश्म्याय च वाच्याय वाच्याय च रेश्म्याय च रेश्म्याय रेश्म्याय च रेश्म्याय च रेश्म्याय च रेश्म्याय च रेश्म्याय च रेश्म्याय रेश्म्याय च नमो नमश्च रेश्म्याय रेश्म्याय च नमः च नमो नमः च नमो वातव्याय वातव्याय नमः च नमो वातव्याय नमो वास्तव्याय वास्तव्याय
नमो नमो वास्तव्याय च वास्तव्याय नमो नमो वास्तव्याय च वास्तव्याय च वास्तव्याय वास्तव्याय च वास्तवाय वास्तवाय च वास्तव्याय वास्तव्याय च वास्तवाय वास्तुवाय वास्तुवाय च वास्तुवाय च वास्तुवाय च वास्तुवाय च वास्तवाय च वास्तवाय वास्तवाय च वास्तुपायेति वास्तुपाय चेति च नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमः च रुद्राय रुद्राय च नमः नमो नमः च नमस्ताम्राय ताम्राय नमश्च नमस्ताम्राय नमः ताम्राय ताम्राय नमो नमः ताम्राय च ताम्राय नमो नमः ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय रुणाय च नमो नमः चारुणाय रुणाय च नमः च नमो नमः च नमः शङ्गाय शङ्गाय नमः च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय पशुपतये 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 च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमः च पशुपतये पशुपतये च नमः पशुपतये इति पशुपतये च नमो नमः च नमः उग्राय उग्राय नमः च नमः उग्राय नमः उग्राय नमो नमः उग्राय च उग्राय नमो नमः उग्राय च उग्राय च चोग्राय उग्राय च भीमाय भीमाय चोग्राय उग्राय च भीमाय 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 च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमः च भीमाय भीमाय च नमः नमो नमश्च नमो अग्रे वधाय नमश्च नमो अग्रे वधाय नमो अग्रे वधाय नमो नमो अग्रे वधाय च चाग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय च चाग्रे वधाय अग्रे वधाय च दूरे वधाय चाग्रे वधाय अग्रे वधाय च दूरे वधाय अग्रे वधायेत्यग्रे वधाय च दूरे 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 वधाय च दोरे वधाय च दोरे वधाय च नमो नमः च दोरे वधाय च नमः दूरे वधायेति दूरे वधाय च नमो नमः च नमो हन्त्रे नमः च नमो हन्त्रे नमो हन्त्रे नमो हन्त्रे च हन्त्रे नमो हन्त्रे च हन्त्रे च हन्त्रे च हनीयसे च हन्त्रे च हनीयसे हनीयसे च हनीयसे च नमो नमः च हनीयसे च नमः नमो नमश्च नमो वृक्षेभ्यो नमश्च नमो वृक्षेभ्यः नमो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो हरिकेशेभ्यो नमः ताराय नमो हरिकेशेभ्यो नमः ताराय हरिकेशेभ्य इति हरिकेशेभ्यः नमः ताराय नमो नमः ताराय नमो नमः ताराय नमो नमः ताराय नमः ताराय नमो नमः ताराय नमः शम्भवे नमः ताराय नमः
नमः शम्भवे शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे च मयो भवे च शम्भवे च मयो भवे शम्भव इति शम्भवे मयो भवे च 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 नमो नमश्च मयो भवे च नमः मयो भवैति मयः भवे च नमो नमश्च च नमः शङ्कराय नमश्च च नमः शङ्कराय नमः शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च मयस्कराय च शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च नमो नमश्च मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च नमः शिवाय नमश्च नमः शिवाय नमः शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय च शिवतराय च शिवाय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च नमो नमश्च शिवतराय च नमः शिवतरायेति शिवतराय च नमो नमश्च नमस्तेऽध्याय नमश्च नमस्तेऽध्याय नमस्तेऽध्याय नमो नमस्तेऽध्याय च तेऽध्याय नमो नमस्तेऽध्याय च तेऽध्याय च तेऽध्याय च कोल्याय च तेऽध्याय च कोल्याय गोल्याय च गोल्याय च कोल्याय च नमो नमश्च कोल्याय च नमः च नमो नमश्च च नमः पार्याय नमश्च च नमः पार्याय नमः पार्याय नमो नमः पार्याय च पार्याय नमो नमः पार्याय च पार्याय च पार्याय च पार्याय च पार्याय च पार्याय च भार्याय च अभार्याय च भार्याय च नमो नमश्च भार्याय च नमः च नमो नमश्च च नमः प्रतरणाय नमश्च च नमः प्रतरणाय नमः प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय च प्रतरणाय चोत्तरणाय च प्रतरणाय चोत्तरणाय प्रतरणायेति प्रतरणाय चोत्तरणायोत्तरणाय च चोत्तरणाय च उत्तरणाय च चोत्तरणायोत्तरणाय च नमो नमः चोत्तरणायोत्तरणाय च नमः उत्तरणाय च नमो नमश्च च नम आधार्याय नमश्च च नम आधार्याय नम आधार्याय नमो नम आधार्याय च चाधार्याय नमो नम आधार्याय च आधार्याय चाधार्याय च लाध्याय च लाध्याय आधार्याय च कार्याय लाध्याय च लाध्याय च लाध्याय च नमो नमश्च लाध्याय च नमः आलाध्यायेत्या लाध्याय च नमो नमश्च षष्ठ्याय नमश्च षष्ठ्याय षष्ठ्याय नमो नमः षष्ठ्याय च षष्ठ्याय नमो नमः षष्ठ्याय च षष्ठ्याय च फेन्याय च षष्ठ्याय च फेन्याय च फेन्याय च फेन्याय च फेन्याय च
च फेन्याय फेन्याय च नमो नमश्च फेन्याय फेन्याय च नमः च नमो नमश्च च नमस्य गत्याय सिगत्याय नमश्च च नमस्य गत्याय नमस्सि गत्याय नमो नमस्सि गत्याय च सिगत्याय नमो नमस्सि गत्याय च सिगत्याय च सिगत्याय सिगत्याय च प्रवाह्याय प्रवाह्याय च सिगत्याय सिगत्याय च प्रवाह्याय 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 च प्रवाह्याय च प्रवाह्याय च प्रवाह्याय च प्रवाह्याय च प्रवाह्याय प्रवाह्याय च प्रवाह्यायेति प्रवाह्याय चेति च नम इरिण्याय नमो नम इरिण्याय च चेरिण्याय नमो नम इरिण्याय च इरिण्याय च चेरिण्याय ऋण्याय च प्रभत्याय प्रभत्याय चेरिण्याय ऋण्याय च प्रभत्याय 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 च प्रभत्याय च प्रभत्याय च प्रभत्याय च प्रभत्याय च प्रभत्याय प्रभत्याय च नमो नमः च प्रभत्याय प्रभत्याय च नमः प्रभत्यायेति प्रभत्याय च नमो नमः च नमः किगुंशिलाय किगुंशिलाय नमः च नमः किगुंशिलाय नमः किगुंशिलाय नमो नमः किगुंशिलाय च किगुंशिलाय नमो नमः किगुंशिलाय च किगुंशिलाय च किगुंशिलाय किगुंशिलाय च क्षयणाय क्षयणाय च किगुंशिलाय किगुंशिलाय च क्षयणाय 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 च क्षयणाय च क्षयणाय च क्षयणाय च क्षयणाय च क्षयणाय क्षयणाय च नमो नमः च क्षयणाय क्षयणाय च नमः च नमो नमः च नमः कपर्दिने कपर्दिने नमश्च च नमः कपर्दिने नमः कपर्दिने कपर्दिने नमो नमः कपर्दिने च कपर्दिने नमो नमः कपर्दिने च कपर्दिने च कपर्दिने कपर्दिने च पुलस्तये पुलस्तये च कपर्दिने कपर्दिने च पुलस्तये च पुलस्तये पुलस्तये च पुलस्तये च पुलस्तये च पुलस्तये च पुलस्तये च पुलस्तये पुलस्तये च नमो नमः च पुलस्तये पुलस्तये च नमः च नमो नमः च नमो गोष्ठ्याय गोष्ठ्याय नमः च नमो गोष्ठ्याय नमो गोष्ठ्याय गोष्ठ्याय नमो नमो गोष्ठ्याय च गोष्ठ्याय नमो नमो गोष्ठ्याय च गोष्ठ्याय च गोष्ठ्याय गोष्ठ्याय च गृह्याय गृह्याय च गोष्ठ्याय गोष्ठ्याय च गृह्याय गोष्ठ्यायेति गोष्ठ्याय गृह्याय गृह्याय च गृह्याय च गृह्याय च गृह्याय च गृह्याय च गृह्याय गृह्याय च नमो नमश्च गृह्याय गृह्याय च नमः च नमो नमः च नमस्तल्प्याय तल्प्याय नमः च नमस्तल्प्याय नमस्तल्प्याय तल्प्याय नमो नमस्तल्प्याय च तल्प्याय नमो नमस्तल्प्याय च तल्प्याय च तल्प्याय तल्प्याय च गेह्याय गेह्याय च तल्प्याय तल्प्याय च गेह्याय जगेह्याय गेह्याय च जगेह्याय च जगेह्याय च जगेह्याय च गेह्याय च गेह्याय गेह्याय च नमो नमः च गेह्याय गेह्याय च नमः नमो नमश्च च नमः काट्याय काट्याय नमश्च च नमः काट्याय नमः काट्याय काट्याय नमो नमः काट्याय च काट्याय नमो नमः काट्याय च काट्याय च काट्याय काट्याय च गह्वरेष्ठाय गह्वरेष्ठाय च काट्याय काट्याय च गह्वरेष्ठाय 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 च गह्वरेष्ठाय च गह्वरेष्ठाय च गह्वरेष्ठाय च गह्वरेष्ठाय च गह्वरेष्ठाय गह्वरेष्ठाय च नमो नमश्च गह्वरेष्ठाय गह्वरेष्ठाय च नमः गह्वरेष्ठायेति गह्वरेष्ठाय च नमो नमश्च च नमो हृदयाय हृदयाय नमश्च च नमो हृदयाय नमो हृदयाय हृदयाय नमो नमो हृदयाय च हृदयाय नमो नमो हृदयाय च हृदयाय च हृदयाय हृदयाय च निवेष्ट्याय निवेष्ट्याय च हृदयाय हृदयाय च निवेष्ट्याय च निवेष्ट्याय निवेष्ट्याय च निवेष्ट्याय च निवेष्ट्याय च निवेष्ट्याय च निवेष्ट्याय च निवेष्ट्याय निवेष्ट्याय च नमो नमश्च निवेष्ट्याय निवेष्ट्याय च नमः निवेष्ट्यायेति निवेष्ट्याय च नमो नमश्च च नमः पागुं सव्याय
नमश्च च नमः पागुं सव्याय नमः पागुं सव्याय नमो नमः पागुं सव्याय च पागुं सव्याय नमो नमः पागुं सव्याय च पागुं सव्याय च पागुं सव्याय च रजस्याय च पागुं सव्याय च रजस्याय रजस्याय च रजस्याय च रजस्याय च रजस्याय च नमो नमश्च रजस्याय च नमः च नमो नमश्च नमः शुष्क्याय नमश्च नमः शुष्क्याय नमः शुष्क्याय नमो नमः शुष्क्याय च नमो नमः शुष्क्याय च शुष्क्याय च शुष्क्याय च हरित्याय च शुष्क्याय च हरित्याय हरित्याय च नमो नमः च हरित्याय च नमः नमो नमश्च नमो लोप्याय नमश्च नमो लोप्याय नमो लोप्याय नमो लोप्याय च लोप्याय नमो लोप्याय च लोप्याय च लोप्याय चोलप्याय च लोप्याय चोलप्याय लप्याय च चोलप्याय च उलप्याय च चोलप्याय च नमो नमः चोलप्याय च नमः च नमो नमः च नमः ऊर्याय नमश्च च नमः ऊर्याय नमः ऊर्याय नमो नमः ऊर्याय च चोर्याय नमो नमः ऊर्याय च ऊर्याय चोर्याय च सौर्याय च सौर्याय च सूर्याय च सूर्याय च सूर्याय च सूर्याय च सूर्याय च च नमो नमः च सूर्याय च नमः च नमो नमः च नमः पर्ण्याय नमश्च च नमः पर्ण्याय नमः पर्ण्याय नमो नमः पर्ण्याय च पर्ण्याय नमो नमः पर्ण्याय च पर्ण्याय च पर्ण्याय च पर्णशज्याय च पर्णशज्याय च पर्णशज्याय पर्णशद्याय च पर्णशद्याय च पर्णशद्याय च पर्णशद्याय च पर्णशज्याय च पर्णशज्याय च नमो नमश्च पर्णशज्याय च नमः पर्णशद्यायेति पर्णशद्याय च नमो नमश्च च नमो पगुरमाणाय नमश्च च नमो पगुरमाणाय नमो पगुरमाणाय नमो पगुरमाणाय च पगुरमाणाय नमो पगुरमाणाय च पगुरमाणाय च पगुरमाणाय च भिघ्नते च पगुरमाणाय च भिघ्नते गुरमाणायेत्यप गुरमाणाय भिघ्नते च भिघ्नते च अभिघ्नते च भिघ्नते च नमो नमः च भिघ्नते च नमः अभिघ्नत इत्यभिघ्नते च नमो नमः च नमः आखिदते नमः च नमः आखिदते नमः आखिदते नमो नमः आखिदते च चाखिदते नमो नमः आखिदते च आखिदते च चाखिदत आखिदते च प्रखिदते च आखिदत आखिदते च प्रखिदते आखिदत इत्याखिदते च प्रखिदते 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 च नमो नमः च प्रखिदते च नमः प्रखिदत इति प्रखिदते च नमो नमः च नमो वो नमश्च च नमो नमः नमो नमो वक्किरिकेभ्यः वो नमो वक्किरिकेभ्यः वक्किरिकेभ्यो वो वक्किरिकेभ्यो देवानां गिरिकेभ्यो वो वक्किरिकेभ्यो देवानां
गिरिकेभ्यो देवानां गिरिकेभ्यो देवानां हृदयेभ्यो देवानां गिरिकेभ्यो देवानां हृदयेभ्यः देवानागुं हृदयेभ्यो देवानागुं हृदयेभ्यो नमो हृदयेभ्यो देवानागुं हृदयेभ्यो नमः हृदयेभ्यो नमो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो हृदयेभ्यो नमो विक्षीणकेभ्यः नमो विक्षीणकेभ्यो नमो विक्षीणकेभ्यो नमो विक्षीणकेभ्यो नमो विक्षीणकेभ्यो नमः विक्षीणकेभ्यो नमो विक्षीणकेभ्यो नमो विजिन्वत्केभ्यो नमो विक्षीणकेभ्यो नमो विजिन्वत्केभ्यः विक्षीणकेभ्य इति क्षीणकेभ्यः नमो विजिन्वत्केभ्यो नमो विजिन्वत्केभ्यो नमो विजिन्वत्केभ्यो नमो विजिन्वत्केभ्यो नमः विचिन्वत्केभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यः विचिन्वत्केभ्य इति चिन्वत्केभ्यः नमः आनिर्हतेभ्यो नमो आनिर्हतेभ्यो नमो आनिर्हतेभ्यो नमो आनिर्हतेभ्यो नमः आनिर्हतेभ्यो नमो आनिर्हतेभ्यो नमः आमीवत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः आनिर्हतेभ्य इच्छामि हतेभ्यः नमः आमीवत्केभ्यो नमो आमीवत्केभ्यः आमीवत्केभ्य इच्छामीवत्केभ्यः ॐ श्रीकण्ठेश्वरार्पणमस्तु हर हर नमः पार्वती पतये हर हर